सर्व रक्ष रक्ष हुं फट् स्वाहा। ओम अग्नि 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 सर्व रक्ष रक्ष हुं फट् स्वाहा। और ಕಲಸಿ ತಲೆ ಮೇಲೆ ಹೋಗಬೇಕು, ಪರಿಚಾರಕ ಶೇಷೋದು ಶುದ್ಧೀಕರಣ ಮಾಡಲು ಸುಲಭನಾಗಬೇಕು. ಓಂ ಶ್ರೀ ಪರಿಚಾರಕ ಶೇಷು ಪ್ರಕ್ಷಭೇದ ಇತಿ ಪರಿಚಾರಕ ರಕ್ಷಂ ಕರೋಮಿ ಸ್ವಾಹ. ಮತ್ತೊಂದು ಸಲ ಅಕ್ಷತ ತೋರಿದಾಗ ಅದಕ್ಕೆ 3 ಸರಿ ಗಂಧ ಸೇರಿಸ್ರಿ. ಓಂ ಶ್ರೀ ಶ್ರೀ ಕ್ಲೀಮಯಮಂ ಶ್ರೀ ಕಲಿಗುಣ ಗಣನಾಥ ಸ್ವಾಮಿ ಸ್ವಾಂ ಶ್ರೀಂ ಕ್ರೂಂ ಸ್ರೌಂ ಸ್ರಂ ಸ್ರಃ ಗಾದೆ ಗಾದೆ ವಿಜ್ಞಾನ ಸ್ಫೋಟೆ ಸ್ಫೋಟೆ ಸಸ್ಮಂಡಲ ಗುರು ಪರವತ್ತಾಂ ಚಿಂತಿತ ಪರಮಧಾಮ ವೇದ ಕ್ಷ ಪಟ್ ಸ್ವಾಹ. हातात अक्षता घ्या. ओम ह्रीं श्रीं क्लीं ऐं श्री कलिगुण गणनाथ स्वामी श्रां श्रीं क्रूं श्रीं स्रौं स्रं स्वाहा. ओम प्रणव राधे राधे विज्ञान स्फोटय स्फोटय सहस्रनाम गुरु बल विद्यां चिंतित परमधाम वेद क्ष पट स्वाहा. ओम ह्रीं श्रीं क्लीं ऐं श्री कलिगुण गणनाथ स्वामी श्रां श्रीं क्रूं श्रीं स्रौं स्रं स्वाहा. ओम प्रणव राधे राधे विज्ञान स्फोटय स्फोटय सहस्रनाम गुरु बल विद्यां चिंतित परमधाम वेद क्ष पट स्वाहा. ನಿಮ್ಮ ಬೋಟಿಗೆ ಸುತ್ತಮುತ್ತ ಹಾಕ್ಬೇಕು, ಹಾಕ್ಬೇಡಲ್ಲ ತುಮच्या बोटीने टाकूया. ओम ह्रीं सर्वविघ्नोपशमनाद सर्वदिक्षुक्षपेतः. ओम ह्रीं श्री अधुनालय प्रवेशयामिति स्वाहा. ओम ह्रीं श्री जनद्वारज्ञापयामिति स्वाहा. भस्तं जिनेन्द्रभवनं भवतापहारे भगवान्मनामि भवसम्भवपूरिहेत बुद्धानुतेन धवलज्वलकोटकोटि नध्वज्वलप्रकरराजविराजमाना द्रष्टं कामरसायनशमनतां द्रष्टं निधीनापरं द्रष्टं सीतरससद्मसमनं द्रष्टं निधिन्तामने किं द्रष्टैरसवानुषैनिकवलैरेभिर्मया तद्ध्रुवं द्रष्टं मुक्तिवा मङ्गलग्रहं द्रष्टे जनश्रीग्रहे जैन सुरन्द्रं श्रीजनानुजर्ना कुलधरं जैन जैकाभिरामः प्रविपरपरमनोकाग्रप्रवाला प्रवर्षदर्शं भक्तितनस्नेकेद श्रेय पदमजगविशतामृषं भगवता मदनवित जनेश्वर पटिलक पुण्यकेन्द्र पुण्यचन्द्रणं पुणातनः इति त्रिभुवन गुरुभुवन त्रिपरितानो मुख भगवतं गुरुभुवन स्थापनं करोमि स्वाहा.